नमः गणेभ्यो गणपति विष्णुभो नमः राधेभ्यो राधपति विष्णुभो नमः वृषभ्यो वृषपति विष्णुभो नमः रूपेभ्यो स्वरूपे विष्णुभो नमः सेनाभ्यः सेनानि विष्णुभो नमः योर्गते विष्णुभो नमः व्यासाधीत विष्णुभो नमः योर्गते विष्णुभो नमः योर्गकार्ये विष्णुभो नमः कालिभ्यः कर्माले विष्णुभो नमः आदिभ्यः पुष्टे विष्णुभो नमः विष्णुभो नमः राष्ट्रपति विष्णुभो नमः भद्राय च रुद्राय च सर्वाय पशुपते च नीलग्रीवाय कंठाय च नागप्रतिने शुक्तिनिषाय च साक्षाशुधर्मणे च निष्ठाय च विष्णुपाय च बुद्धिमते च स्वाय च वामनाय च वर्गीयसे च राजसौधे च राजमधुराय च राजराय च सिद्ध्याय च वस्पत्याय च आदियाय च द्वितीयाय च ज्येष्ठाय च कनिष्ठाय च पूर्वजाय च वरजाय च मध्यमाय च पहलवाय च जगन्याय च विज्ञाय च सिद्ध्याय च प्रसन्नाय च जाम्याय च शील्याय च योग्याय च उस्मन्याय च पूर्वजाय च हल्याय च वन्याय च कक्षाय च वाच सर्वाय च अष्ठेनाय च सुरधाय च सूराय च भेदिने च कवचिने च सर्वणे च गुरुधिने च चित्रेनाय च दिव्याय च हरण्याय च विष्णवे च पुरुषाय च खंगणे च बुद्धिमते च स्नेहवे च विधिने च स्वायुधा सुधर्मणे च सिद्ध्याय च विद्याय च काट्याय च नित्याय च आदियाय सरस्याय च आदियाय च विशन्ताय च आदित्याय च विद्याय च ध्याय च विद्याय च ध्याय च विद्याय च ध्याय च वर्ध्याय च वात्याय च नित्याय च वास्तव्याय च वास्तुपाय च वासोमाय च रुद्राय च ताम्राय च अरुणाय च शंभवे च पशुपतये च गौराय च भीमाय च देवधाय च